मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि मङ्गलं भगवान् शम्भो मङ्गलं मृगवध्वज मङ्गलं पार्वतीनाथ मङ्गलाय तनोहरः। वधद्रियाशम्य ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। हस्तौ प्रक्षालनं ऋषिकेशाय गोविन्दाय नमो नमः। शरीरपवित्रीकरणम् ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः। ॐ पुण्डरीकाक्षः पुनादु। ॐ पुण्डरीकाक्षः पुनादु। पुनादु पुण्डरीकाक्षः। यजमान भाले स्वस्ति तिलकं कुर्यात्। आदित्या वसवो रुद्रा विश्वे देवा मरुद्गणाः तिलकं देव रक्षन्तु धर्मकामार्थसिद्धये। हस्ते अक्षपुष्पादिकं गृहीत्वा।